शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानां एकदन्तमुपास्महे वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याश्चुस्तन्नमामि गजाननम् शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओं नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो मुनिभ्यो गुरुभ्यः। కిందటి వారం మనం ఈ సవర్ణ సంజ్ఞ తుల్యాస్య ప్రయత్నం సవర్ణం అని తాల్వాది స్థానం ఆభ్యంతర ప్రయత్నశ్చ యస్య ఏన తుల్యం తన్మిథః పరస్పరం, తన్మిథః అంటే పరస్పరం అని అర్థం, సవర్ణ సంజ్ఞం స్యాత్. నామ యస్య వర్ణస్య తాల్వాది స్థానం ఏన అన్యవర్ణేన తాల్వాది స్థానేన సమానం భవతి, తుల్యం భవతి. ఏవం రీత్యా యస్య వర్ణస్య ఆభ్యంతర ప్రయత్నః అన్యవర్ణస్య ఆభ్యంతర ప్రయత్నేన తుల్యం భవతి. తదనీం తయోః ద్వయోః వర్ణయోః సవర్ణ సంజ్ఞా స్యాత్ ఇత్యర్థః. స్థాన ప్రయత్న వర్ణస్య ఆదౌ స్థానం స్వీకర్తవ్యం, ఏవం అన్యస్యాపి వర్ణస్య స్థానం స్వీకర్తవ్యం. ఉభయోః స్థానయోః తుల్యత్వం భవేత్. ఏవం రీత్యా ఏకస్య వర్ణస్య ప్రయత్నం అన్యవర్ణస్య ప్రయత్నం ఉభయోః సామ్యం స్యాత్. తదనీం స్థాన ప్రయత్నయోః తుల్యత్వేన ఉభయోః వర్ణయోః సవర్ణ సంజ్ఞా భవతి ఇత్యభిప్రాయః. అనంతరం పూర్వత్రా సిద్ధం ఇది సూత్రం ఆరబ్ధం. పూర్వత్రా సిద్ధం ఇత్యత్ర అధికారోయం ఇది భవతి. పూర్వత్రా సిద్ధం ఏతత్ న పునః ప్రేషయామి. దృశ్యతే వా? పశ్యంతు. అలం పశ్యంతు. పూర్వత్రా సిద్ధం ఏతత్ సూత్రం అష్టాధ్యాయ్యాం అష్టమ అధ్యాయే ద్వితీయ పాదే ప్రథమం సూత్రం. తత్ర కుండల్యాం వర్తతే పశ్యంతు. అష్ట ద్వౌ ఏకం నామ అష్టాధ్యాయాం ధ్యాయ్యాం అష్టమః అధ్యాయः. తత్ర ద్వితీయः పాదः. ద్వితీయపాదే ప్రథమం సూత్రం. అతః ఇతః పూర్వం నామ అష్టమ అధ్యాయస్య ద్వితీయపాదస్య ప్రథమసూత్రాత్ పూర్వం సప్త అధ్యాయాः గతాः. అనంతరం అష్టమ అధ్యాయే ఏకः పాదः గతः. అతః తత్సమూహస్య సపాద సప్తాధ్యాయీ ఇది నామ.
सपाद नाम एकपाद सहित अधिकतया अष्टमाध्याय संबंधी एकः पादः वर्तते। अतः सपाद सप्ताध्यायी इति तस्य नाम। अनन्तरम् एतत् सूत्रात् अनन्तरं केवलं पादत्रयं वर्तते। नाम अष्टमाध्याये द्वितीयपादः, तृतीयपादः, चतुर्थपादः, पादत्रयम्। अस्य त्रिपादी इति व्यवहारः। सपाद सप्ताध्यायी त्रिपादी इति। एतत् सूत्रम् अतीव महत्वपूर्णं सूत्रम्। अधिकारोऽयम् इत्युक्तम्। षड्विधानि सूत्राणि वर्तन्ते। तत्र अधिकारसूत्रम् इति कश्चन भेदः। संज्ञासूत्रं भवति, परिभाषासूत्रं भवति, विधिसूत्रम्, अधिकारसूत्रम्, अतिदेशसूत्रं, नियमसूत्रम् इति षड्विधानि सूत्राणि भवन्ति। तेषु अन्यतमः अधिकारः इति अधिकारसूत्रम्। एतत् किं करोति इति चेत् इतः परं प्रतिसूत्रं गच्छति। इतः प्रभृति नाम अष्टमाध्याये द्वितीयपादे एतत् प्रथमसूत्रं खलु। इतः अनन्तरं द्वितीयसूत्रे, तृतीयसूत्रे एवं द्वितीयपादं समाप्तिपर्यन्तम्, अनन्तरं तृतीयपादसमाप्तिपर्यन्तम्, अनन्तरं चतुर्थपादसमाप्तिपर्यन्तम्, एवं रीत्या संपूर्ण अष्टाध्यायीं प्रति। एतत् द्वितीयपादे प्रथमं सूत्रम्, इतः परं चतुर्थपादे अन्तिमसूत्रपर्यन्तम् एतत् सूत्रं गच्छति। गत्वा किं करोति? पूर्वत्र असिद्धं, पूर्वत्र असिद्धं, पूर्वत्र असिद्धम् इति वदति प्रतिसूत्रे। पूर्वत्र नाम तत्र त्रल्, सप्तम्यास्त्रल्, त्रा इति सप्तमी विभक्त्यर्थे भवति। सप्तमी विभक्त्याः स्थाने त्रल् प्रत्ययः भवति। अतः पूर्वत्र नाम पूर्वस्मिन् विषये एतत् सूत्रम् असिद्धं भवति इति वदति। अत्र किमस्ति? अष्टमः अध्यायः द्वितीयः पादः प्रथमं सूत्रम्, अनन्तरं द्वितीयं सूत्रं, तृतीयं सूत्रम्, एवं क्रमशः वर्तन्ते। प्रतिसूत्रं गत्वा एतत् सूत्रं किं वदति? पूर्वसूत्रविषये एतत् असिद्धं भवति, पूर्वसूत्रविषये एतत् असिद्धं भवति, एवं वदति। इतः पूर्वं समूहः वर्तते। सपाद सप्ताध्यायी इति एकः समूहः अस्ति। तत् सर्वमपि एतस्मात् सूत्रात् पूर्वमेव भवति। अतः तत्सर्वस्मिन् विषये नाम तत्सर्वसमूहविषये अपि इतः परं यत् सूत्रम् आगच्छति तत्तत् सूत्रम् असिद्धं भवति। यदा कदाचित् प्रक्रियादशायाम् एकत्र सूत्रद्वयं प्रवर्तते। एकं सूत्रं सपाद सप्ताध्यायी स्थितम्, अन्यत् सूत्रं त्रिपादी स्थितं भवति चेत् तदानीं किं भवति? सपाद सप्ताध्यायी पूर्वं, त्रिपादी अनन्तरं परम्। अतः पूर्वं प्रति नाम पूर्वविषये सपाद सप्ताध्यायी विषये त्रिपादी स्थानि सर्वाणि सूत्राणि असिद्धानि भवन्ति। किं भवति तदानीं? सपाद सप्ताध्यायीस्थ सूत्रविषये त्रिपादीस्थ सूत्राणि असिद्धानि भवन्ति।
अतः तदानीं किं भवति? सपादसप्ताध्यायी सूत्रमेव प्रवर्तते, त्रिपादी सूत्रम् असिद्धं भवति। किञ्च त्रिपाद्यामपि एतत् सूत्रं प्रतिसूत्रं गच्छति। पूर्वत्रासिद्धमिति सूत्रं इतः परं प्रतिसूत्रं गच्छति। अतः तस्यामपि त्रिपाद्यामपि अथवा पादत्रये अपि पूर्वं प्रति परम् असिद्धं स्यात्। नाम अत्रैव पश्य, द्वितीयसूत्रे प्रवर्तमाने तृतीयम् असिद्धं भवति, तृतीयसूत्रे प्रवर्तमाने चतुर्थम् असिद्धं भवति, चतुर्थे प्रवर्तमाने पंचमम् असिद्धं भवति। एवं रीत्या संपूर्ण पर्यन्तम् अन्तिमं सूत्रम् आ आ। अतः किमभवतु? सपाद सप्ताध्यायी स्थित सूत्राणां विषये एवं त्रिपाद्यामपि पूर्वसूत्र विषये अन्ते विद्यमानम् अ आ इति सूत्रम् असिद्धमेव भवति। अतः सर्वप्रक्रियानन्तरं, नाम सर्वापि प्रक्रिया समाप्ता, अन्ते अ आ इति सूत्रं प्रवर्तते। अतः एवं वदति तत्र, अस्य च अ आ इति सूत्रे पश्यन्तु, अ आ इति विवृतम् अनूज्य संवृतः अनेन विधीयते। अनेन सूत्रेण विवृतम् अनूज्य, नाम विवृत अकारम् उच्चरित्वा तस्य उच्चारणं कृत्वा अनेन सूत्रेण संवृतः अकारः विधीयते। नाम अन्ते किं कर्तव्यं? विवृत अकारस्थाने संवृत अकारः कर्तव्यः, तदानीं प्रयोगः भवति। अतः प्रयोगे अकारः ह्रस्व अकारः संवृतः, प्रक्रियादशायां तु विवृतम्। अतएव उपरि तथा उक्तं, ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं, प्रक्रियादशायां तु विवृतमेव। यदा प्रक्रिया चलति तदानीं ह्रस्व अकारः विवृतमेव भवति। प्रक्रियायाः सम्पूर्त्यनन्तरम् अन्ते प्रयोगः भवति। अतः प्रयोगसमये विवृत अकारः संवृतत्वेन परिणमते इत्युक्तम्। एतत् सूत्रकारेण ज्ञापितम्। एवं भवति इति सूत्रकारेण पाणिनिना सूचितं। केन सूचितम्? अ आ इति सूत्रेण सूचितम्। अ आ इति सूत्रं किं वदति? विवृतम् अकारम् उद्दिश्य संवृतम् अकारं विधत्ते। नाम विवृताकारस्य स्थाने संवृताकारः भवति। प्रक्रियादशायां विवृतः अकारः, तदनन्तरम् अन्ते संवृतः भवति। तत् कथं भवति, अस्माभिः कथं ज्ञायते इति चेत् सूत्रं, तथा च सूत्रं पूर्वत्र सिद्धम् अधिकारोऽयम्। तेन नाम अधिकारसूत्रत्वात् सपाद सप्ताध्यायीं प्रति त्रिपादी असिद्धा। पूर्वसमूहः समूहद्वयमस्ति। इदानीम् अष्टाध्याय्यां समूहद्वयं, सपाद सप्ताध्यायी इति एकः समूहः, त्रिपादी इति अन्यः समूहः। सपाद सप्ताध्यायीं प्रति सर्वा अपि त्रिपादी असिद्धा भवति। अनन्तरमपि त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं स्यात्। त्रिपाद्यामपि यदा एकत्र सूत्रद्वयं प्रवर्तते तदा पूर्वसूत्रदृष्ट्या परसूत्रम् असिद्धं भवति। अतः अतीव मुख्यं सूत्रं सम्पूर्णायाम् अष्टाध्याय्याम् इदं सूत्रम् अतीव मुख्यम्। उत्तरत्र प्रक्रियास्थलेषु
पुनः अस्य स्मारणं क्रियते, प्रक्रियादशायां ज्ञायते अस्य सूत्रस्य प्रयोजनम्। इदानीं केवलम् एवं रीत्या अर्थं गृह्णन्तु। पूर्वस्मिन् विषये नाम सपादसप्ताध्यायी विषये त्रिपादी असिद्धा भवति। एवमेव त्रिपाद्यामपि पूर्वसूत्रं प्रति परसूत्रं शास्त्रमिति वदन्ति। पूर्वं प्रति परं शास्त्रम् असिद्धं स्यात्। अनन्तरं यत्नः द्विधा इत्युक्तम्। आभ्यन्तरयत्नः बाह्यप्रयत्नः इति। तत्र आभ्यन्तरप्रयत्नम् इतः पूर्वमेव विवृतं। स्पृष्ट ईश स्पृष्ट विवृत संवृत भेदात् इति चतुर्ध आभ्यन्तर प्रयत्नम् उक्तम्। इदानीं बाह्यप्रयत्नः उच्यते। बाह्यप्रयत्नस्तु एकादशधा। एकादश प्रकाराः बाह्यप्रयत्नाः सन्ति। बाह्यप्रयत्नस्तु एकादशधा। एकवारम् उपरि चलति। विवारः, संवारः, श्वासः, नादः, घोषः, अघोषः, अल्पप्राणः, महाप्राणः, उदात्तः, अनुदात्तः, स्वरितः च इति। विवारः, संवारः केषाञ्चित् वर्णानां विवार प्रयत्नः भवति, इतरेषां संवारः भवति। एतत् प्रतिद्वन्द्वी नाम विवार संवार इति एतत् उभयम् एकस्य न भवति। विवारः इति प्रयत्नः कस्यचित् भवति, ततो अन्यस्य संवारः इति प्रयत्नं भवति। तदुपरि स्पष्टीक्रियते विवारः संवारः। एवमेव श्वासः नादः केषाञ्चित् श्वासप्रयत्नः भवति, केषाञ्चित् नादप्रयत्नः भवति। घोषः अघोषः केषाञ्चित् अघोषः भवति, केषाञ्चित् घोषः भवति। घोषः अघोषः। एवमेव केषाञ्चित् अल्पप्राणः, अन्येषां महाप्राणः। अनन्तरम् उदात्तः, अनुदात्तः, स्वरितः इति। एतत्त्रयम् अचामेव भवति। हलाम् एष विभागः न भवति। उदात्तः, अनुदात्तः, स्वरितः इति अयं भेदः अचामेव भवति। इतः पूर्वमेव अस्माभिः उक्तम्। उच्चैरुदात्तः, नीचैरनुदात्तः, समाहारस्वरितः इत्युक्तम्। उदात्त अनुदात्त स्वरित भेदः अचां भवति। इतरे भेदाः प्रयत्नाः हलां भवति। पश्यन्तु। खयां यमाः नाम केषां वर्णानां विवार श्वास अघोष प्रयत्नाः भवन्ति, एवं केषां वर्णानां संवारादि प्रयत्नाः भवन्ति इति अयं विषयः अत्र स्पष्टीक्रियते। खयां यमाः खयः अः कः पौ विसर्गः शरः एव च एते श्वासानुप्रदानाः अघोषाश्च विवृण्वते कंठं। तावत्पर्यन्तम् अर्धानुसारेण विभागः। खयां यमाः खयः कः पौ विसर्गः शर एव च एते श्वासानुप्रदानाः अघोषाश्च विवृण्वते कंठम्। अन्ये तु इतरेषां प्रयत्नान् वदति। आदौ खयां
तत्र प्रत्याहारसूत्राणि वर्तन्ते खलु, तदनुसारेण खै प्रत्याहारः ख फ छ ठ थ चटतौ कपै कपै इत्यत्र यकारः अन्ते विद्यमानः यकारः इत्संज्ञकः, तेन सह उच्चरितः आदिवर्णः खकारः खफ छट थ चटतौ इति सूत्रे आदौ खकारः अस्ति। सः खकारः यकारेण प्रत्याहारः खै इति प्रत्याहारः। खै प्रत्याहारे वर्गाणां प्रथमद्वितीयवर्णाः भवन्ति। पश्यन्तु एकवारं। ख फ छ ठ थ एते पञ्चवर्णाः पञ्चवर्गेषु द्वितीयवर्णाः ख फ छ ठ थ। अनन्तरं चटतौ कपै च ट त कप एते प्रथमवर्णाः। अस्माकम् अभ्यासवशात् कचटतप इति वदामः। पञ्चवर्णाः वर्गानुसारेण क्रमशः प्रथमवर्णाः क च ट त प इति पञ्चवर्णाः। अनन्तरं द्वितीयवर्णाः ख छ ठ थ फ इति पञ्चवर्णाः। आहत्य एते दशवर्णाः वर्गेषु प्रथमद्वितीयवर्णाः। एते वर्णाः अनन्तरम् एतत् खयः यमाः इति वर्तते, तद् विवृणोमि अनन्तरम्। अह्कः पौ अह्कः पौ इत्युक्ते ककारात् पूर्ववर्तिनी अर्धविसर्गः, एवं पकारात् पूर्ववर्तिनी अर्धविसर्गः। ककारात् पूर्वं विद्यमानस्य जिह्वामूलीयः इति नाम, पकारात् पूर्वं विद्यमानस्य उपध्मानीयः इति नाम। एवं जिह्वामूलीय उपध्मानीयौ इति वक्तुं शक्यते। अह्कः नाम जिह्वामूलीय उपध्मानीयौ। अनन्तरं विसर्गः, अनन्तरं शरः शर् शशसर् इत्यत्र शशसर् तत्र अन्ते रेफः वर्तते। रेफेण सह उच्चरितः शकारः नाम शर् इति प्रत्याहारः। शर् प्रत्याहारे शा शा स एते वर्णाः। इदानीं पुनः एकवारं पश्यन्तु। वर्गप्रथमद्वितीयवर्णाः जिह्वामूलीयौ उपध्मानीयौ शशस इति एते वर्णाः एते श्वासानुप्रदानाः नाम श्वासप्रयत्नवन्तः, एवं अघोषप्रयत्नवन्तः। विवृण्वते कण्ठं नाम विवारप्रयत्नवन्तः। नाम श्वास अघोष विवारप्रयत्नाः। एतत् प्रयत्नत्रयं खयां जिह्वामूलीयौ पद्मानीययोः विसर्गस्य स श स इति वर्णानां च भवति। किञ्च श्लोके खयां यमाः इति वर्तते। यमाः वस्तुतः यमा इति शब्दस्य ट्विन्स् इत्यर्थः, परन्तु अत्र व्याकरणे ककारस्य पूर्वं ककारसदृशः वर्णः एवं खकारस्य पूर्वं खकारसदृशः वर्णः, तस्य यमः इति नाम। अयं वर्णः प्रातिशाख्ये प्रसिद्धः वर्तते। अस्माकं लौकिकभाषायां साधारणतया यमः इति नोच्यते, द्वित्वाक्षरमिति वदामः। ककारस्य ककारः इति भवति खलु, द्वित्वाक्षरमिति वदामः। परन्तु
प्रातिशाख्ये यमः इति वदन्ति। पलिक्नी पलिक्नी च तत्र ककारद्वयं भवति। तत्र पूर्वककारः यमः भवति। चख्नतुः तत्र खकारः, अग्निः तत्र गकारः, घ्नन्ति इति तत्र घकारः, का खा गा घा एते यमाः। येषु यमेषु खयः के भवन्ति? केवलं ककारः खकारः, एतद्वौ खयौ भवतः। गकारः घकारः खयः न भवन्ति। अतः यमयोः ककार खकारयोः एवं रीत्या यदि इतरत्रापि चवर्गे टवर्गे तवर्गे पवर्गे यः तत्र साधारणतया द्वित्वाक्षरमिति वदामः सः यमः इति अत्र उच्यते। तेषां नाम खये खै इति कदा खयाः तेषु खैवर्णेषु विद्यमानानाम् एवं द्विरुक्तिरूपाणां यमानाम् अपि एते प्रयत्नाः भवन्ति। श्वास विवार अघोष इति एते प्रयत्नाः भवन्ति। अतएव खयां यमाः इत्युक्तं। नाम खयां ये यमाः सन्ति तेषाम् एवं खै प्रत्याहारघटितानां वर्णानां जुह्वामूलीय उपध्मानीययोः विसर्गस्य शेषस इति वर्णानां च एतेषां सर्वेषामपि श्वासः अघोषः विवारः इति प्रयत्नत्रयं भवति। इतरेषाम् अन्ये तु तत्र वर्तते श्लोके कंठम् अन्ये तु घोषाः स्युः संवृता नादभागिनः। अन्ये वर्णाः के भवन्ति? तृतीय चतुर्थ पंचम वर्णाः। प्रतिवर्गं तृतीय चतुर्थ पंचम वर्णाः। प्रथम द्वितीय वर्णाः श्वासाः, तृतीय चतुर्थ वर्णाः तृतीय चतुर्थ पंचम वर्णाः नादाः। एवं श्वास नाद विभागः श्वासता नादता इति वदन्ति भाषाशास्त्रे। नाम एते वर्णानां श्वासत्वम् इतरेषां नादत्वम्। वर्गेषु प्रथम द्वितीय वर्णानां जुह्वामूलीय उपध्मानीय विसर्गाणां शेषस इति वर्णानां च श्वासः विवारः अघोषः इत्येते प्रयत्नाः। इतरेषाम् इतरे वर्णाः के इति चेत् तत्र तृतीय चतुर्थ पंचम वर्णाः वर्तन्ते। अनन्तरं शेषस हल् इति यवरट् यवरल लन् यवरल इति वर्णानाम्। अनन्तरं शेषसः शेषस गताः ह इति वर्तते। अतः यरलवः हयवरट् इति सूत्रं वर्तते। हयवरट् लन् इति। अतः हयवरल इति वर्णाः भवन्ति। प्रतिवर्गं तृतीय चतुर्थ पंचम वर्णाः। हयवरल इति वर्णाश्च नादाः भवन्ति। नादाः घोषाः एवं संवृत संवाराः। अन्ये इति के भवन्ति? अन्ये इत्युक्ते वर्गाणां तृतीय चतुर्थ पंचम वर्णानाम् अनन्तरं तेषामेव यमानाम् इति अपि वक्तुं शक्यते। अनन्तरं यरलवः इति वर्णानां च प्रयत्नत्रयं घोष संवार नाद प्रयत्नाः भवन्ति। एवं तत्र बुद्धौ स्थापयन्तु
श्वासाः नादाः श्वासाः नादाः प्रतिवर्गं प्रथमद्वितीय वर्णाः एवं शेषसा एते श्वासाः भवन्ति अन्ये नादाः भवन्ति अन्ये नाम तृतीय चतुर्थ पंचमाः एवं यरलवः इति वर्णाश्च नादाः भवन्ति तत्र प्रयत्नत्रयम् एवं रीत्या स्मृतौ भवेत् श्वास अघोष विवार एतत्त्रयम् एकः समूहः अनन्तरं नाद संवार घोष एतत्त्रयम् अन्यः समूहः श्वास अघोष विवार एतत्त्रयम् एकं समूहम् अन्यत् त्रयं नाम नाद घोष संवार एतत्त्रयम् अन्यत् एवं रीत्यापि स्मृतौ स्थापयन्तु अनन्तरम् अल्पप्राण महाप्राण विभागः तत्र अयुग्मा वर्गयमगाः यणश्च अल्पासवः स्मृताः अयुग्माः नाम एकं त्रि पञ्च प्रथमवर्णं तृतीयवर्णं पञ्चमवर्णम् एते अयुग्मवर्णाः भवन्ति युग्म नाम सरि अयुग्म बेसि अतः अयुग्मवर्णाः नाम प्रथम तृतीय पंचमाः एवं यणः यण् प्रत्याहारः यवरट् लण् यण् नाम यवरल यावरल एते वर्णाः अल्पप्राणा अल्पासवः अल्पप्राणाः स्मृताः एवं रीत्या वर्गेषु प्रथम तृतीय पंचम वर्णाः यरलव यवरट् लण् यवरल इति एते वर्णाश्च अल्पप्राण प्रयत्नवन्तः भवन्ति तदेव अत्र वचनरूपेण विवरणं करोति वर्गेषु आद्यानां चतुर्णां पंचमे परे मध्ये यमो नाम पूर्वसदृशः वर्णः प्रातिशाख्ये प्रसिद्धः अयं यमः इति वर्णः प्रातिशाख्ये वर्तते प्रातिशाख्या इति प्रतिवेदशाखम् एकः ग्रन्थः वर्तते सः ग्रन्थः प्रातिशाख्यम् इत्युच्यते नाम वेदसम्बन्धी व्याकरणरूपः ग्रन्थः सः नाम वेदे यत्र यत्र छेदः कर्तव्यः यत्र स्वरः यथा भवति एवं रीत्या वेद उच्चारण संबंधी अथवा वेद मंत्र संबंधी किंचित् व्याकरणरूपः ग्रन्थः तत् प्रातिशाख्यम् इत्युच्यते तत्र यमः इति वर्णः प्रसिद्धः तत् कथं वर्तते कुत्र भवति इति चेत् विवरणं करोति वर्गेषु आद्यानां चतुर्णां तत्र कवर्गे काख गाघ आद्याः चतुर्वर्णाः तेषां पंचमे वर्णे परे पंचमवर्णं नकारः वा एवं तत्र प्रतिवर्गं पंचमवर्णः वर्तते तस्मिन् पंचमवर्णे परे मध्ये यमो नाम पूर्वसदृशो वर्णः तत्र वयं तु ककारस्य द्वित्वं गकारस्य द्वित्वम् इति वदामः परन्तु ते द्वित्वम् इति ते तथा न वदन्ति पूर्वसदृशो वर्णः भवति नाम ककारस्य नकारे परे नकारः पञ्चमवर्णः यस्मिन् कस्मिन् वर्गे वा भवतु पञ्चमवर्णः नकारे परे ककार सदृशः वर्णः अन्यः आगच्छति
अतः पलिक् ककारद्वयं वर्तते, पलिक्किनीः। एवं च खनतुः, तत्रापि नकारे परे खकारः वर्तते, पूर्वसदृशो वर्णः नाम खकारसदृशः वर्णः अन्यः आगच्छति, सः यमः। एवम् अग्निः, तत्रापि नकारे परे गकारः अन्यः आगच्छति। घ्नन्ति, अत्रापि नकारे परे घकारस्य अन्यः तत्सदृशः अन्यः गकारः आगच्छति। एते का ख गा घ क्रमेण कख गाघेभ्यः परे तत्सदृशा एव यमाः। नकारे परे पंचमवर्णे परे पूर्वस्मिन् स्थाने तथा अथवा पूर्वं विद्यमानाः वर्णाः का ख गा घ तेभ्यः परत्वेन तत्सदृशः अन्यः वर्णः आगच्छति, सः वर्णः यमः इत्युच्यते। अतः ककारसदृशः यः अन्यः ककारः आगतः सः ककारः यमः। एवं गकारसदृशः अन्यः गकारः यमः, एवं रीत्या ज्ञातव्यम्। तत्र इदानीम् उपरि विद्यमान श्लोकस्य विवरणं करोति। नाम तत्र यमशब्दस्य विवरणार्थम् एतत् सर्वं लिखितम्। अनन्तरं तत्र वर्गाणां प्रथमद्वितीयाः खयः प्रतिवर्गं प्रथमद्वितीयवर्णाः स्वीकर्तव्याः। नाम काखा चा चा टा ठा ता था पा फा एते खयः इत्युच्यन्ते, प्रथमद्वितीयाः खयः। तथा तेषामेव यमाः, तत्र तत्सदृशः वर्णः अन्यः यदा आगतः ते यमाः इत्युच्यन्ते, तेषामेव यमाः। अनन्तरं जिह्वामूलीय उपध्मानीयौ विसर्गः शशसाः च इति एतेषां विवारः श्वासः अघोषः एते प्रयत्नाः भवन्ति। अन्येषां तु, अन्येषां नाम तत्र तृतीय चतुर्थ पंचमवर्णाः यरलवः इत्येतेषां वर्णानां संवारः नादः घोषः इति वर्गाणाम्। अनन्तरम् अल्पप्राणमहाप्राणविभागः। वर्गाणां प्रथमतृतीयपञ्चमाः प्रथमतृतीययमौ यरलवाश्च अल्पप्राणाः अन्ये महाप्राणाः। तत्र प्रथमतृतीयपञ्चमवर्णाः ज्ञाताः एव, तेषामेव तत्र प्रथमतृतीययमौ इत्यपि वदति। नाम तत्सदृशवर्णः यत्र आगच्छति, नाम ककारः, तृतीयवर्णः गकारः, तत्र गकारः आगच्छति, अन्यः गकारः, तत्सदृशः यः प्रथमवर्णसदृशः यः ककारः, एवं तृतीयवर्णसदृशः यः गकारः प्रथमतृतीययमौ। अनन्तरं यरलव एते सर्वे, एतेषां सर्वेषामपि अल्पप्राणप्रयत्नः भवति। अन्ये महाप्राणाः, इतरे वर्णाः महाप्राणाः भवन्ति। नाम वर्गेषु प्रथम तृतीय पंचमवर्णानाम् अनन्तरं यरलवः इति वर्णानां च, यरलव हा इति न भवति, यरलवाश्च अल्पप्राणाः खलु, यरलव इति एतेषां च अल्पप्राणप्रयत्नः भवति। अन्येषां नाम द्वितीयचतुर्थवर्णानां शशसः इति वर्णानां च महाप्राणप्रयत्नः भवति। या रा ला वा एतेषाम् अल्पप्राणप्रयत्नः, शा शा साः एतेषां महाप्राणप्रयत्नः भवति इति एवं रीत्या तत्र विभाग बाह्यप्रयत्न विषये विभागः ज्ञातव्यः। बाह्यप्रयत्नाश्च यद्यपि सवर्णसंज्ञायाम् अनुपयुक्ताः तथापि आन्तरतम्यपरीक्षायाम् उपयोक्ष्यन्त इति बोध्यम्। सवर्णसंज्ञायां
वर्ण उत्पत्ति स्थानम आभ्यंतर प्रयत्नम एतद्वयमेव स्वीक्रियते तुल्यास्य प्रयत्नम इति सूत्रे ताल्वादि स्थानम आभ्यंतर प्रयत्नश्च इत्येतद्वयम् इत्युक्तम् तत्र बाह्य प्रयत्नस्य अवकाशः नास्ति तस्य आवश्यकता एव नास्ति तर्हि एतेषाम् उपयोगः कः इति प्रश्ने समाधानं वदति सवर्णसंज्ञायां यद्यपि अनुपयुक्ताः एते एकादश बाह्यप्रयत्नाः सवर्णसंज्ञायां यद्यपि अनुपयुक्ता नाम एतेषाम् उपयोगः यद्यपि नास्ति तथापि आन्तरतम्य परीक्षायाम् उत्तरत्र प्रक्रियादशायां सादृश्य परीक्षा भवति सादृश्य परीक्षा नाम कुत्रचित् हकारः भवति हकारस्य स्थाने परसवर्णः भवति इति वदति तत्र परे ककारः भवति ककारस्य सवर्णाः क ख ग घ एकवर्ग वर्णाः ते सर्वेपि सवर्णाः भवन्ति अतः क ख ग घ ङ इति पञ्चवर्णाः सन्ति तत्र ङकारः अनुनासिकः अतः त्यज्यते चत्वारः वर्णाः सन्ति हकारः कीदृशः तादृश एव परसवर्णः अत्र आगच्छति नाम हकारस्थाने क ख ग घ ङ इति एतेषु एकः वर्णः आगच्छति सः कः इति ज्ञातुम् एते बाह्यप्रयत्नाः आवश्यकाः भवन्ति नाम बाह्यप्रयत्नरीत्या हकारः महाप्राणः अतः तत्र विद्यमान क ख ग घ ङ इति एतेषु पञ्चवर्णेषु महाप्राणप्रयत्नाः केषां वर्तते केवल खकार घकारयोरेव वर्तते कुत इति चेत् प्रथम तृतीय पंचमवर्णाः अल्पप्राणाः अतः द्वितीय चतुर्थवर्णाः महाप्राणाः अतः हकारस्य स्थाने योग्यः वर्णः कः भवति इति चेत् तत्र द्वौ वर्तेते खकारः घकारः अनन्तरं पुनः तत्र परीक्षणं कर्तव्यं नाम हकारेण सदृशं वर्णं किं खकारः भवति वा घकारः भवति वा इति इदानीं श्वासनादप्रयत्नभेदं स्वीकुर्वन्ति तत्र हकारः श्वासः यरलवः हकारः नादः तत्र महाप्राणयोः द्वौ महाप्राणौ स्तः खकारः घकारः तत्र खकारः श्वासः भवति घकारः नादः भवति अतः महाप्राणस्य नादप्रयत्नकस्य हकारस्य स्थाने महाप्राणः नादप्रयत्नकः घकारः एव आगच्छति खकारः नागच्छति न आगच्छति एवं रीत्या अस्माभिः ज्ञातव्यं भवति अतः प्रक्रियादशायाम् आन्तरतम्य परीक्षा इति इतः पूर्वं मया यदुक्तं तदेव आन्तरतम्य परीक्षा नाम सादृश्य परीक्षा सादृश्य परीक्षा समये हकारस्थाने यः वर्णः आगन्तुं योग्यः इति परीक्षणं कर्तुं शक्यते परीक्षा कथं क्रियते बाह्यप्रयत्नानां स्वीकरणेन तद्वारा सादृश्यपरीक्षा क्रियते अतः सवर्णसंज्ञायां यद्यपि बाह्यप्रयत्नाः अनुपयुक्ताः तथापि आन्तरतम्यपरीक्षायाम् एते प्रयत्नाः उपयोक्ष्यन्ते एतेषाम् उपयोगः तत्र भवति इति बोध्यम् इति अस्माभिः ज्ञातव्यम् इत्युक्तम् तत्र
भवद्भिः एतावत्पर्यन्तं यदुक्तं तत् ज्ञातप्रायमेव भवति, तथापि किञ्चिदत्र दर्शयितुम् इच्छामि एकवारं। पुनः दर्शयामि। अत्र पश्यन्तु। अत्र वर्तते वा न वा, तत् वर्तते वा न वा, नास्ति वा? पश्यन्तु एकवारं। बाह्यप्रयत्नाः 11 तत्र एकः समूहः, त्रयाणाम् एकः समूहः, विवारः, श्वासः, अघोषः, एषः एकः समूहः। संवारः, नादः, घोषः, एषः अन्यः समूहः। तत्र प्रथम समूहे नाम विवार, श्वास, अघोष प्रयत्नाः सन्ति। एते बाह्यप्रयत्नाः केषां वर्णानां भवति इत्युक्तौ तत्र अधः वर्तन्ते का ख च छ ट ठ त थ प फ श ष स। एतेषां विवार, श्वास, अघोष प्रयत्नाः भवन्ति। अन्यः समूहः संवारः, नादः, घोषः। एते केषां भवन्ति इति चेत् तत्र तृतीय, चतुर्थ, पंचम वर्णाः प्रतिवर्गं गाघाङ, जाझाङ, डाढाण, दाधान, बाभाम, यवरलः। एतेषां वर्णानां संवारः, नादः, घोषः इति एते प्रयत्नाः भवन्ति। अनन्तरं अल्पप्राण महाप्राण विभागः। तत्र प्रतिवर्गं प्रथम, तृतीय, पंचमाः अल्पप्राणाः, द्वितीय, चतुर्थाः महाप्राणाः। यवरल एते अल्पप्राणाः, शशसः एते महाप्राणाः। अतः अल्पप्राणाः कागाङ, चाजाय, टाडाण, तादान, पाबाम, यवरल। महाप्राणाः ख, घ, छ, झ, ठ, ढ, थ, ध, फ, भ, शशसः एते महाप्राणाः। एवं रीत्या विभागः ज्ञातव्यः। एवं अचः विभागः इतः पूर्वमेव उक्तः। उदात्तानुदात्तस्वरिताः एतत्त्रयम् अचामेव भवति, हलां न भवति। अस्तु, एवं रीत्या वयं तत्र वर्णानां स्थान, प्रयत्न, विवेकः अस्माभिः ज्ञायते। तत्र प्रयत्नविषये आभ्यन्तरप्रयत्नः, बाह्यप्रयत्नः, एतद्वयमपि एतावत्पर्यन्तम् उक्तम्। अनन्तरं किञ्चित् उपरि गच्छामः। पश्यन्तु। अतः बाह्यप्रयत्नाः यद्यपि सवर्णसंज्ञायाम् अनुपयुक्ताः, तथापि आन्तरतम्यपरीक्षायाम् उपयोक्ष्यन्ते इति बोध्यम्। तत्र व्याकरणे वर्णानां
సాంకేతికనామాని వదతి. కాదయో మావసానాః స్పరిశాః. కకార ప్రభృతి మకార పర్యంతం నామ వర్గపంచకం. కవర్గः చవర్గः టవర్గः తవర్గः పవర్గः. తత్ర ప్రథమవర్ణः కకారः, పంచమవర్గే అంతిమవర్ణः మకారः. अतः ककार प्रभृति मकार पर्यन्तं ये वर्णाः वर्तन्ते नाम पंचविंशति वर्णाः भवन्ति. प्रतिवर्गं पंचवर्णाः आहत्य पंचविंशति वर्णाः. एते सर्वे स्पर्शाः. यरलवा अन्तस्थाः, शशसः ऊष्माणः, अचः स्वराः. अन्यः नाम अन्यत् नाम स्वराः इति. अह्कः पौ इति. कपाभ्यां प्राक् अर्धविसर्गसदृशौ जुह्वामूलीय उपध्मानीयौ. ककारस्य प्राक् विद्यमानः अर्धविसर्गः जुह्वामूलीयः भवति. पकारात् प्राक् विद्यमानः अर्धविसर्गः उपध्मानीयः भवति. अम् महा इति अचः परौ अनुस्वार विसर्गौ. अम् इत्यत्र अकारात् अनन्तरं विद्यमानः अनुस्वारः भवति. अह इत्यत्र अकारात् परत्वेन विद्यमानः विसर्गः इति भवति. विसर्गः भवति इति स्थानप्रयत्नविवेकः. एतावत्पर्यन्तं वर्णानां स्थानानि, आभ्यन्तरप्रयत्नानि एवं बाह्यप्रयत्नानि च उक्तानि. एतेषाम् अवधारणम् आवश्यकम् अवश्यं. नाम इतः पूर्वमेव मया उक्तं सवर्णसंज्ञाविषये तत्र वर्णानां स्थानानि प्रयत्नानि च अवश्यं जानीयुः. अनन्तरं तत्र प्रक्रियादशायाम् आन्तरतम्यपरीक्षायां बाह्यप्रयत्नाः ज्ञातव्याः भवन्ति. अतः एतेषाम् अवगाहनम् अतीव आवश्यकम्. अनन्तरं सवर्णसंज्ञाविषये किञ्चित् अधिकतया किञ्चित् वदति. रुलुवर्णयोः मिथः सावर्ण्यं वाच्यम्. वस्तुतः सवर्णसंज्ञा कयोः वर्णयोः भवति इति चेत् तुल्यौ स्थानप्रयत्नौ ययोः स्तः तौ सवर्णौ भवतः. तुल्यौ स्थानप्रयत्नौ ययोः स्तः तौ वर्णौ सवर्णौ भवतः. यदा स्थानभेदः भवति तदानीं सवर्णसंज्ञा न भवति. ऋटुरषाणां मूर्धा इति ऋकारस्य मूर्धस्थानम् उक्तम्. लुतुलसानां दन्ताः इति लुकारस्य दन्तस्थानम् उक्तम्. अतः रु लु इति अनयोः वर्णयोः स्थानसाम्यं नास्ति. अतः तौ सवर्णौ न भवतः. इतः पूर्वं यदुक्तं तुल्यास्य प्रयत्नं सवर्णमिति सूत्रं तद्रीत्या ऋकार लुकारयोः सवर्णसंज्ञा न भवति. परन्तु भाषा प्रयोगरीत्या तत्र सवर्णसंज्ञा आवश्यकी. अतः किञ्चित् योजनं वार्तिकं लिखितम्. इतः पूर्वमुक्तम् उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते. सूत्रोक्तविषयस्य उक्तविषयस्य अनुक्तविषयस्य दुरुक्तविषयस्य च चिन्ता वार्तिककार्येण क्रियते. अतः ऋलुवर्णयोः सवर्णसंज्ञा आवश्यकी. परन्तु तत् सूत्रकारेण नोक्तम्. अतः अनुक्तं विषयं स्वीकृत्य वार्तिककारः एतद् वार्तिकं विरचितवान्. ऋलुवर्णयोः मिथः सावर्ण्यं वाच्यं. नाम यद्यपि ऋकार लुकारयोः स्थानभेदः वर्तते
तथापि अनयोः वर्णयोः सवर्णसंज्ञा स्वीकर्तव्या इत्युक्तवान्। उल्वर्णयोः मिथः परस्परं सावर्ण्यं सवर्णसंज्ञा वाच्यं वक्तव्या इत्यर्थः। एवं सवर्णसंज्ञा यत्र आवश्यकं तत्र न प्राप्तं। सूत्रकारेण उक्तरीत्या ऋडुवर्णयोः सवर्णसंज्ञा न प्राप्ता। कुतः? स्थानभेदात्। यत्र अनावश्यकं तत्र प्राप्तं तद् विवृणोति। अकार हकारयोः, इकार शकारयोः, ऋकार शकारयोः, लुकार सकारयोश्च मिथः सावर्ण्ये प्राप्ते तत्र अकुह विसर्जनीयानां कंठः इत्युक्तम्। तेन अकारस्य ककारस्य च एकमेव स्थानं, कंठस्थानमेव। अकारः कंठ्यः भवति, हकारः कंठ्यः भवति। एवं विवृतमूष्मणां स्वराणां च, ऊष्मणां स्वराणां नाम अचाम्, ऊष्मणां नाम शेषसः ऊष्माणः। अतः ऊष्मणां स्वराणां च विवृतमेव प्रयत्नम्। अतः अकारस्य विवृतं प्रयत्नं, ह अकुह हकारस्य च विवृतं प्रयत्नम्। एवञ्च किमभवतु? स्थानप्रयत्नयोः समत्वं जातम्। अकारः कंठ्यः, हकारः कंठ्यः। एवं अकारस्य विवृतं प्रयत्नं, हकारस्य च विवृतं प्रयत्नं। काबट्टी अतः स्थानप्रयत्नयोः साम्यात् तयोः सवर्णसंज्ञा प्राप्ता। एवं रीत्या इकार शकारयोः इचुयशानान्तालु, इकारः तालव्यः, शकारः तालव्यः। एवं इकार अच्, इकारः अच्, शकारः ऊष्मा, विवृतमूष्मणां स्वराणां च। अतः विवृतप्रयत्नं समानं उभयोरपि। अतः इकार शकारयोः स्थानप्रयत्नसाम्यात् सवर्णसंज्ञा प्राप्ता। एवमेव ऋकार शकारयोः ऋटुरषाणां मूर्धा, ऋकारः मूर्धन्यः, शकारः मूर्धन्यः। एवं ऋकारः विवृतः, शकारः अपि विवृतः। अतः स्थानप्रयत्नसाम्यात् ऋकार शकारयोः सवर्णसंज्ञा प्राप्ता। एवमेव लुकार सकारयोः, लुकारः लुतुलसानां दन्ताः, लुकारः दञ्चः, सकारः दञ्चः। एवं लुकारस्य सकारस्य च विवृतमेव प्रयत्नम्। अतः स्थानप्रयत्नसाम्यात् तु लुकार सकारयोः सवर्णसंज्ञा प्राप्ता। एवं रीत्या अज्झलोः अचां हलां च परस्परं सवर्णसंज्ञा आगच्छति। एवं रीत्या अकार अकारः अचु, हकारः हल्। अतः अकार हकारयोः, इकार शकारयोः, ऋकार शकारयोः, लुकार सकारयोश्च मिथः सावर्ण्ये प्राप्ते, नाम सवर्णसंज्ञायां प्राप्तायां तदानीं किमुक्तवान्? नाज्झलौ, न अज्झलौ। अज्झलौ अच् हल्, अच् च हल् च अज्झलौ। अज्झलौ सवर्णं न अनर्थम् इत्यर्थः। तुल्यास्य प्रयत्नं सवर्णं खलु। अतः अज्झलौ सवर्णौ न भवतः इत्यर्थः अस्य सूत्रस्य। न अज्झलौ इति
एकः पदच्छेदः न आज्झलौ इति अनन्तरं वदामः आज्झलौ आसहितः अच् आच् आ अच् आच् इति भवति आच् हल् च आज्झलौ आज्झलौ सवर्णौ न भवतः आज्झलौ सवर्णौ न भवतः इत्यर्थः आदौ अज्झलौ इति स्वीकुर्वन्तु अतः अचः हलश्च परस्परं सवर्णसंज्ञा न भवति इत्यर्थः अनेन किमभवत् उपरि अकार हकारयोः इकार शकारयोः ऋकार शकारयोः लुकार सकारयोः एवं अज्झलोः सवर्णसंज्ञा प्राप्ता अतः एतत् सूत्रं किं वदति अज्झलोः परस्परं सवर्णसंज्ञा न भवति अतः सवर्णसंज्ञा अचाम् अज्भिरेव सवर्णसंज्ञा हलां हल्भिरेव सवर्णसंज्ञा भवति किन्तु परस्परम् अचां हलां च परस्परं सवर्णसंज्ञा यदा कदापि न भवति तज्ज्ञेयम् अनन्तरं तत्र आकारसहितः अच् आच् इति वदति अचां हलां च परस्परं सवर्णसंज्ञा न भवति इत्येतावता तत्र सम्पूर्णं प्रयोजनं न सिद्धम् अतः तत्र आकारः अपि प्रसृष्टः नाम मध्ये क्षिप्तः तत्र न अज्झलौ सवर्णदीर्घसन्धिः नाज्झलौ न आज्झलौ तत्रापि सवर्णदीर्घसन्धिः नाज्झलौ नाम सूत्रस्य स्वरूपे भेदः नास्ति अज्झलौ इति विभागे अथवा आज्झलौ इति विभागे वा सूत्रं नाज्झलौ इत्येव दृश्यते अज्झलौ इति विभागं कर्तुं शक्नुमः आज्झलौ इति विभागेपि स्वरूपे दोषः नास्ति तत्र आकारः प्रसृष्टः नाम मध्ये क्षिप्तः आच् नाम किम् इति चेत् आकारसहितः अच् आच् इत्युक्तवान् आकारेण युक्तः अच् आच् भवति इत्युक्तम् अत्र किञ्चित् सूक्ष्मतया ज्ञातव्यम् अस्ति किमिति चेत् प्रत्याहारसूत्राणि सन्ति तत्र ऐ उन् ऋलुक् ए ओङ् ऐ औच् तावत्पर्यन्तम् अचिति प्रत्याहारः अयौच् इत्यत्र चकारेण अयौण् इत्यत्र अकाराः मिलित्वा उच्यते अचिति तत्र के वर्णाः सन्ति अ इ उ ऋ लु ए ओ ऐ औ एते वर्णाः सन्ति तत्र आ इ उ ऋ लु एतेषां दीर्घाः वा प्लुताः वा तत्र न सन्ति ऐ दीर्घः अस्ति प्लुतः नास्ति औ ऐ औ ए ओ एते चत्वारः अपि तत्र दीर्घाः एव उक्ताः तेषां प्लुताः सन्ति प्लुताः नोक्ताः अतः अचु प्रत्याहारेण के वर्णाः स्वीक्रियन्ते इति चेत् अ इ उ ऋ लु एते ह्रस्वाः अपि च ऐ ओ ए ओ ऐ औ
एते दीर्घाश्च अच् प्रत्याहारेण स्वीक्रियन्ते। इदानीम् अकारस्य दीर्घः वर्तते, प्लुतः वर्तते, एवं विभागः उक्तः उपरि। आकारः अयम् अच् प्रत्याहार अंतर्गतः नास्ति, नाम अच् प्रत्याहारे आकारः नास्ति। नास्ति चेत् उपर्युक्त सवर्णसंज्ञा निषेधः आकारस्य न भवति। अकारस्य हकारस्य च तत्र अकारः अच् प्रत्याहारे वर्तते, हकारः हल् प्रत्याहारे वर्तते। अतः अज्झलौ न सवर्णौ नाज्झलौ इत्युक्तत्वात् अचः हलस्य परस्परं सवर्णसंज्ञा न भवति। ह्रस्व अकारः एव अच् प्रत्याहारे वर्तते। अतः ह्रस्व अकारस्य हकारस्य च परस्परं सवर्णसंज्ञा न भवति इति ज्ञायते। परन्तु आकारस्य हकारस्य च सवर्णसंज्ञा भवति। कुतः? आकारः अच् प्रत्याहारेण न स्वीक्रियते। स्वीकर्तुं शक्यते इति नोक्तम्। अकारस्य भेदाः सन्ति इति उक्तं, परन्तु अकारेण सर्वे अपि अकाराः स्वीकर्तव्याः इति सूत्रकारेण नोक्तम्। जागरूकतया चिन्तयन्तु। सूत्रकारः प्रत्याहारसूत्रेषु अ इ उ ऋ लु एतेषां ह्रस्वाणाम् एव पाठं कृतवान्, तत्र उक्तवान्। दीर्घाणां प्लुतानां वा तत्र प्रवेशः नास्ति। यदा अच् प्रत्याहारं स्वीकुर्मः तदानीं तत्र विद्यमानानां वर्णानामेव अच्संज्ञा भवति। आकारः तत्र नास्ति, अतः आकारः अच् भवति इति वक्तुं न शक्यते। तदानीं नाझलौ इति सूत्रेण इतः पूर्वं किमुक्तम्? अज्झलौ सवर्णसंज्ञौ न स्तः इत्युक्तम्। अच् प्रत्याहारेण आकारः न स्वीकृतः, अतः अयं निषेधः आकारहकारयोः न वर्तते। परन्तु तत्र ह्रस्वदीर्घप्लुत उदात्त अनुदात्त स्वरित इति भेदः, अनुनासिक अननुनासिक भेदः, एवं रीत्या एकस्य अचः 18 भेदाः उक्ताः। परन्तु एकेनैव वर्णेन अकारेण 18 भेदाः अकाराः स्वीक्रियन्ते इति सूत्रम् एतावत्पर्यन्तं नोक्तम्। अतः एतस्मिन् सन्दर्भे किं भवति? प्रत्याहारसूत्रेषु विद्यमानानाम् अच् प्रत्याहारघटितानाम् एव अच्संज्ञा भवति। तत्र आकारः नास्ति, अतः तस्य अच्त्वं न भवति। इदानीम् आकार हकारयोः सवर्णसंज्ञा भवितुमर्हति। भवतु नाम किं दोषः इति कदाचित् प्रश्नं कुर्युः। दोषः अस्ति इति उपरि वदति। विश्वपाभिः इत्यत्र विश्वपा शब्दात् तु तृतीय बहुवचने भिस् प्रत्ययः। तत्र विश्वपा तत्र आकारः विद्यते। आकारस्य हकारस्य च यदि सवर्णसंज्ञा भवति, यदि सवर्णसंज्ञा भवति तदानीं तत्र होढः इति सूत्रेण हकारस्य ढकारः विहितः। सः ढकारः आकारस्यापि भवेत्। कुतः? आकारः हकारयोः सवर्णसंज्ञा अस्ति, अतः हकारस्य विहितः ढकारः आकारस्थाने अपि भवेत् कदाचित्। अतः आकार हकारयोरपि सवर्णसंज्ञा निषेधः कर्तव्यः। अतः
अत्र अच् इत्यत्र आकारं योजयित्वा आच् इत्युक्तम्। अतः आच् नाम आकारस्य अचां च हल्भिः सवर्णसंज्ञा न भवति इति फलितार्थः। तेन किं भवति? विश्वभाभिः इत्यत्र आकारस्य हकारेण सह सवर्णसंज्ञा न भवति, तदानीं ढकारस्य प्राप्तिः न भवति, दोषः नास्ति इत्युक्तम्। तर्हि ईकारादीनामपि तत्र प्रवेशः नास्ति खलु, तत्रापि कश्चन दोषः भवेद् वा इति चेत् तादृशस्थलं किमपि नास्ति। दैवात् ईकारस्य शकारेण सवर्णसंज्ञायाम् ईकारस्थाने करिष्यमाणः कोऽपि नास्ति। एवं रीत्या अन्यत्र यत्र कुत्रापि दोषः नागतः, एकं केवलम् आकारस्य हकारेण सह सवर्णसंज्ञायां सत्यां ढकारस्य प्राप्तिः आगता। तन्निवारणार्थम् अत्र आच् इत्युक्तं, नाम आकारसहितः आच्, आकारसहितः अच् आच् भवति। एवम् आचः हलश्च सवर्णसंज्ञा न भवति इति उक्तम्। इदानीं पश्यन्तु, आकारसहितः अच् आच् इत्युच्यते। स च नाम आच् च, आच् हल् च इति एतौ मिथः सवर्णसंज्ञौ न स्तः। इतः पूर्वमेव अच् प्रत्याहारगतवर्णाः उक्ताः, अतः अच् प्रत्याहारघटितवर्णानां हलां च सवर्णसंज्ञा न भवति। अपि च अधिकतया किमुक्तम्? आकारस्य हलश्च सवर्णसंज्ञा न भवति इत्युक्तम्। तेन कारणेन नाम अझलोः परस्पर सवर्णसंज्ञा निषेधेन दधि इत्यस्य हरति शीतलं षष्ठं सान्द्रम् इत्येतेषु परेषु यणादिकन्ना दधि हरति अकार हकारयोः यदि सवर्णसंज्ञा स्यात् तर्हि किं भवति? हकारस्य अचित्वं भवति। कुतः? अकार हकारयोः सवर्णसंज्ञा अस्ति, तदानीम् अचिपरे इको एणचि सूत्रेण दधि इत्यस्य इकारस्य स्थाने यकारः भवेत्। एवं शीतलं तत्र शकारस्य इकारस्य सवर्णसंज्ञा अस्ति, इचुवेशानान्तालु इत्यनेन। यदि इकारशकारयोः सवर्णसंज्ञा स्यात् तर्हि दधि इत्यत्र इकारः अस्ति, तत्र शकारस्य च सवर्णसंज्ञा अस्ति खलु इकारशकारयोः, अतः सवर्णे अचि सवर्णदीर्घः भवति। अतः दधि शीतलम् इत्यत्र सवर्णदीर्घः भवेत्। एवं रीत्या षष्ठं ऋटुरषाणां मूर्धा तत्र ऋकारस्य शकारस्य सवर्णसंज्ञा स्यात्, तथा यदि सवर्णसंज्ञा स्यात् तत्र अकार ऋकारयोः किं भवति? ऋकारस्य अचित्वे आद्गुणः इति गुणः, तत्र इकारः खलु, तर्हि गुणः न भवति। इकारस्य असवर्णे अचुपरे यणादेशः भवति। एवं सान्द्रं लुकारस्य सकारस्य सवर्णसंज्ञा स्यात्, यदि लुकार सकारालकि सवर्णसंज्ञा नटयते सकारः अचु भवति, अतः दधि इत्यत्र इकारः अचु वर्तते। इकारस्य अचुपरकत्वे अत्रापि अकार इकार लुकारयोः यणादेशः भवेत्। एवं रीत्या दधि इत्यत्र इकारस्य हरति इति हकारे परे, शीतलम् इत्यत्र शकारे परे, षष्ठम् इत्यत्र शकारे परे, सान्द्रम् इत्यत्र सकारे परे यणादिकन्ना, तत्र यणादिकारे यणादिकं नाम यणादेशः भवेत्, क्वचित् सवर्णदीर्घः भवेत्। एतेषां प्रवृत्तिः नास्ति। कुतः? अज्झलोः सवर्णसंज्ञा निषेधात्। अन्यथा दीर्घादीनामिव हकारादीनामपि ग्रहणकशास्त्रबलात् अचित्वं स्यात्। अन्यथा यदि एवं रीत्या नाज्झलौ
इत्यत्र अज्जलोः सवर्णसंज्ञा न निषिध्येत चेत् न उच्येत चेत् किं भवेत्? यथा अकारेण स्वसवर्णानां ग्रहणम् उत्तरत्र सूत्रे वदति, अकारेण स्वसवर्णानाम् 18 वर्णानां ग्रहणं भवति इति वदति। एवं रीत्या सवर्णस्य हकारस्यापि ग्रहणं भवति, तथा कष्टं भवति। अन्यथा दीर्घादीनामिव हकारादीनामपि ग्रहणकशास्त्रबलात्, ग्रहणकशास्त्रमिति उपरि आगच्छति तत् सूत्रं, तस्य नाम ग्रहणकशास्त्रमिति वदन्ति। ग्रहणकशास्त्रबलात् अचित्वं स्यात्। अकारेण यदि हकारः स्वीकृतश्चेत् अच् प्रत्याहार घटकः वर्णः भवति, तदानीम् अकारस्य अचित्वं भवति, हकारस्यापि अचित्वं भवति। यदि अचित्वं भवति, अचिपरे यत् यत् कार्यं प्रवर्तते तत् सर्वमपि अत्रापि आगच्छति। अतः तन्निवारणार्थं किं कृतम्? अचः हल्भिः सवर्णसंज्ञा न भवति, न आज्जलौ इत्युक्तम्। तत्र आकारस्य प्रत्येक प्रयोजनं वर्तते, अतः आच् इत्युक्तम्। बहुत अनन्तरम् अणुदित्सवर्णस्य च प्रत्ययः, एतत् सूत्रमेव ग्रहणकशास्त्रम् इति वदन्ति। भवतु एतावता अलं किञ्चित् भवतां कष्टमेव भाति, अतः जागरूकतया ज्ञातुं प्रयत्नः कर्तव्यः। शास्त्रं कष्टं दुर्वगाहमित्यर्थः इति भट्टोजी महाशयेन उक्तम्। अतः व्याकरणशास्त्रं कथं भवति, तत्र आलोचनाविधानं कथं भवति इति विषयः अस्माभिः ज्ञायते इदानीम्। अतः किञ्चित् किञ्चित् अवगाहनं प्राप्तुं प्रयत्नः कर्तव्यः। अपि च किञ्चिदहं वदामि, तत्र प्रतिकक्ष्यं सर्वे आगच्छन्तु, नो चेत् तत्र अनुस्यूतता भग्ना भवति। तदनन्तरं यदि कक्षाद्वयं नागच्छति चेत् अनन्तरविषयः यद्युच्यते तदानीं भवद्भिः ज्ञातुं कष्टतरं भवति। अतः प्रतिकक्ष्यम् अवश्यम् आगच्छन्तु। अपि च सूचनां करोमि, यदि कक्षाद्वयं वा कक्षात्रयं वा भवन्तः आगन्तुम् अलसाः भवन्ति चेत् तदानीम् उपरि उपरि भवतां नामानि समूहतः निष्कास्यन्ते, तत्र मोहमाटं किमपि नास्ति। कुत इति चेत् अतीव श्रद्धया पठितव्यम्। अहम् अतीव श्रमेण पाठयामि, अतः अयं श्रमः व्यर्थः न स्यात् इति मम अभिप्रायः। अतः प्रतिकक्ष्यम् अवश्यम् आगच्छन्तु। यदि ज्ञातुं न शक्नुवन्ति तर्हि भवतां सन्देहम् अहं निवारयामि। तत्र संज्ञाप्रकरण समाप्त्यनन्तरं भवतां सन्देहानां समाधानम् अथवा यत्किञ्चित् आवश्यकं चेत् विवरणं पुनः पुनः पाठनं च करिष्यामि। मम विज्ञापना श्रद्धया अवश्यं प्रतिकक्ष्यम् आगच्छन्तु। अपि च कक्षानन्तरं पुनः कक्षा सप्ताहे भवति, अतः एतन्मध्यकाले सम्यक् यत् पूर्वं ज्ञातं तत्सर्वमपि सम्यक् पठन्तु। यथाशक्ति कण्ठस्थीकरणं कर्तुं प्रयत्नं कुर्वन्तु।
कुत इति चेत् समस्तमपि ग्रन्थः कौमुदी ग्रन्थः एतत् प्रकरणद्वयस्य उपरि स्थितं नाम संज्ञाप्रकरणं परिभाषाप्रकरणम् एतद्वयम् अवश्यं बुद्धौ भवेत् बुद्धौ भवेत् नाम यदा कण्ठस्थं भवति तदानीमेव भवति अतः कण्ठस्थं कुर्वन्तु यत्र कुत्रापि सन्देहः स्यात् मां पृच्छन्तु यथाशक्ति अहं सुलभतया बोधयितुं प्रयत्नं करोमि मध्ये मध्ये यदि भवतां कष्टमिति चेत् आन्ध्रभाषायामपि अहं वदिष्यामि अस्तु तावत् अलम् स्वस्ति।